61तमः सर्गः। मधुवनप्रवेशः। ततो जाम्बवतो वाक्यम् अगृह्णत वनौकसः अङ्गदप्रमुखा वीरा हनूमांश्च महाकपिः प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःसराः महेन्द्राग्रम् परित्यज्य पुप्लुवः प्लवगर्षभाः मेरुमन्दरसङ्काशा मत्ता इव महागजाः छादयन्त इवाकाशम् महाकाया महाबलाः सभाज्यमानम् भूतैः तमात्मवन्तम् महाबलम् हनुमन्तम् महावेगम् वहन्त इव दृष्टिभिः राघवे चार्थनिर्वृत्तिम् कर्तुम् च परमम् यशः समाधाय समृद्धार्थाः कर्मसिद्धिभिरुन्नताः प्रियाख्यानोन्मुखाः सर्वे सर्वे युद्धाभिनन्दिनः सर्वे रामप्रतीकारे निश्चितार्था मनस्विनः प्लवमानाः खमुत्पत्य ततस्ते काननौकसः नन्दनोपममासेदुः वनम् द्रुमलतायुतम् यत्तन्मधुवनम् नाम सुग्रीवस्याभिरक्षितम् अधृष्यम् सर्वभूतानाम् सर्वभूतमनोहरम् यद्रक्षति महावीर्यः सदा दधिमुखः कपिः मातुलः कपिमुख्यस्य सुग्रीवस्य महात्मनः ते तद्वनमुपागम्य बभूवुः परमोत्कटाः वानरा वानरेन्द्रस्य मनःकान्ततमम् महत् ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनम् महत् कुमारम् अभ्ययाचन्त मधूनि मधुपिङ्गलाः ततः कुमारस्तान् वृद्धान् जाम्बवत् प्रमुखान् कपीन् अनुमान्य ददौ तेषाम् निसर्गम् मधुभक्षणे ततश्चानुमताः सर्वे सम्प्रहृष्टावनौकसः मुदिता प्रेरिताश्चापि प्रनृत्यन्तो भवंस्ततः गायन्ति केचित् प्रणमन्ति केचिन्नृत्यन्ति केचित् प्रहसन्ति केचित् पतन्ति केचित् विचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परम् केचिदुपाश्रयन्ते परस्परम् केचिदुपाक्रमन्ते परस्परम् केचित् उपब्रुवन्ते परस्परम् केचित् उपारमन्ते द्रुमाद् द्रुमम् केचित् अभिद्रवन्ति क्षितौ नगाग्रान्निपतन्ति केचित् महीतलात् केचित् उदीर्णवेगा महाद्रुमाग्राण्यभिसम्पतन्ति गायन्तमन्यप्रहसन्नुपैति हसन्तमन्यप्ररुदन्नुपैति रुदन्तमन्यप्रणदन्नुपैति नदन्तमन्यप्रणुदन्नुपैति समाकुलम् तत् कपिसैन्यमासीत् मधुप्रपानोत्कटसत्त्वचेष्टम् न चात्र कश्चिन्न बभूव मत्तो न चात्र कश्चिन्न बभूव तृप्तः ततो वनम् तैः परिभक्ष्यमाणम् द्रुमांश विध्वंसि तपत्रपुष्पान् समीक्ष्य कोपादधिवक्त्रनामा निवारयामास कपिः कपींस्तान् स तैः प्रवृद्धैः परिभत्स्यमानो वनस्य गोप्ता हरिवीरवृद्धः चकार भूयो मतिमुग्रतेजा वनस्य रक्ष्याम् प्रतिवानरेभ्यः उवाच कांश्चित् परुषाणि दृष्टम् असक्तमन्यांश्च तलैर्जघान समेत्य कैश्चित् कलहम् चकार तथैव साम्नोपजगाम कांश्चित् स तैर्मदात् सम्परिवार्य वाक्यैः बलाच्च तेन प्रतिवार्यमाणैः प्रधर्षितस्त्यक्तभयैः समेत्य प्रकृष्यते चाप्यनवेक्ष्य दोषम् न कैस्तु दन्तो दशनैर्दशन्तस्तलैश्च पादैश्च समापयन्तः। मदात् कपिं तं कपयः समग्रा महावनं निर्विषयं च चक्रुः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24सहस्रिकायां संहितायां सुन्दरकाण्डे मधुवनप्रवेशो नाम 61तमः सर्गः।